कश्चन सामान्यतः परिचयः। याः विद्याः समग्रस्य भारतीयवाङ्मयस्य मूलानि सन्ति तासां विद्यानां सामान्यतः कश्चन परिचयः अस्मिन् कोर्स् मध्ये दीयते। अग्रे तावत् वेदिक् सैन्सेस् फौण्डेशन् इत्यस्ति। नाम तेषाम् अध्ययनं कथं, तत्र शास्त्राणाम् अध्ययनं वयं सामान्यतः प्रयोगं कुर्मः। शास्त्रं, वेदः अथवा विद्या, दर्शनानि इति एवं रीत्या तत्र प्रयोगं कुर्मः। तर्हि कः भेदः? सूक्ष्मः भेदः अस्ति। विद्या इत्यस्य अर्थः भिन्नः अस्ति। शास्त्रं नाम भिन्नमेव भवति, दर्शनं नाम भिन्नं भवति इति तेषां यः सामान्यतः कश्चन भेदः अस्ति, भेदस्य परिचयः, अपि च शास्त्रस्य अध्ययनं कथं कर्तव्यं, शास्त्रस्य अध्ययनार्थमपि कश्चन उपायः वर्तते। यदि तम् उपायं वयं जानीमः, सर्वाण्यपि शास्त्राणि वयम् अवगन्तुं शक्नुमः। इदानीं पुनः प्रत्येकतः न्यायशास्त्रस्य अध्ययनम् एवं समग्रस्य न्यायशास्त्रस्य अध्ययनम् इत्युक्ते प्रायः एकः मनुष्यः स्वसमग्रजीवने करोति चेदपि न समाप्यते। तथा अस्ति न्यायशास्त्रम्। अथवा व्याकरणशास्त्रमपि तथा अस्ति। तत्र भाष्यं, वार्तिकानि एवं रीत्या तत् बृहत् गच्छति। इदानीम् अत्र शास्त्रस्य अध्ययनं कथं कर्तव्यम् इति एकं सूत्रं वयं स्वीकुर्मः चेत् तर्हि अन्यान्यपि शास्त्राणि वयम् अनायासेन सर्वदा गुरुः भवेत् इति नियमः नास्ति। आरम्भे शास्त्राणाम् अध्ययनं कथमिति एकं सूत्रं वयं स्वीकुर्मः चेत् सर्वदा गुरुः भवेत् इति नियमः नास्ति। गुरुं विनापि वयम् अध्येतुं शक्नुमः। तथा सामर्थ्यम् अस्मासु वर्धते। तदर्थम् एतत् कोर्स् निर्मितम् अस्ति। सामान्यतया सर्वाणि शास्त्राणि एतद् आदाय एव गच्छन्ति अनुबन्धचतुष्टयम् इति। आरम्भे सर्वेषु अपि शास्त्रेषु अनुबन्धचतुष्टयम् इति वदन्ति। आरम्भे कः अस्य शास्त्रस्य अधिकारी, कः एतत् पठितुम् इच्छति, अथवा अस्य अध्ययने कस्य योग्यता अस्ति इति अधिकारविषये प्रथमं वदन्ति। अनेन शास्त्रेण अथवा अनेन ग्रन्थेन किं प्रतिपाद्यते सः विषयः। भवतु भवान् अधीतवान्, इमं ग्रन्थम् अधीतवान् चेत् अन्ते ग्रन्थस्य अध्ययनेन किं प्रयोजनं भवता इति आरम्भे एव वदन्ति। तर्हि सुलभं किमस्ति अत्र इत्युक्ते तादृशं प्रयोजनमहं प्राप्तुम् इच्छामि चेत् प्रवृत्तिं करोमि, नो चेत् न। आरम्भतः अन्तपर्यन्तं पठित्वा अरे मम कृते किमपि न लब्धम् इति अन्ते गत्वा एवं वैराग्यस्य प्राप्तेः अपेक्षया आरम्भे एव ग्रन्थकाराः वदन्ति भोः एतत् प्रयोजनमस्ति, अयं विषयः अस्ति, भवान् एतादृशः अधिकारी अस्ति चेत् अस्मिन् ग्रन्थे प्रविशतु। यत्र कुत्रापि भवन्तः वेदान्तं वा स्वीकुर्वन्तु, अलङ्कारं वा स्वीकुर्वन्तु, यत्र कुत्रापि वा भवन्तः स्वीकुर्वन्तु, शास्त्रस्य स्वरूपम् एवं भवति। तत्र अनुबन्धचतुष्टयम् इति विषयः तत्र भवति। अनन्तरम् एवं रीत्या बहवः विषयाः तत्र भवन्ति। अपि च शास्त्रनिरूपणपद्धतिः एकः एव क्रमः, सर्वेषु अपि शास्त्रेषु एकः एव क्रमः अस्ति। उद्देशः, लक्षणं, परीक्षा इति एवमेव क्रमेण सर्वाण्यपि शास्त्राणि निरूप्यन्ते। एवं रीत्या तत्र शास्त्रस्य अध्ययनार्थं मूलभूताः विषयाः के सन्ति तेषाम् अध्ययनं, तेषां परिचयः अत्र अस्मिन् कोर्स् मध्ये लभ्यते। एतस्य कृते वयं BSF इति वदामः। तस्य तावत् फौण्डेशन् किमस्ति, वेदिक् शास्त्रस्य अध्ययनार्थं फौण्डेशन् किम् इति अत्र पाठ्यते। तदनन्तरम् अग्रे गत्वा वेद 2 इति अस्ति। तत्र विशिष्य ऋग्वेदस्य परिचयः। ऋग्वेदे कानिचन सूक्तानि स्वीकृत्य, उदाहरणार्थं नासदीयसूक्तम् इति प्रसिद्धम् एकं सूक्तमस्ति। तत्र सृष्टेः विषयः उच्यते, समग्रस्य प्रपञ्चस्य सृष्टिः कथं जाता इति। तत्र तावत् विशिष्य ग्रन्थं पठित्वा एव वयं जानीमः, केवलं सामान्याकारेण इति न। ग्रन्थं तस्य व्याख्यानं पठित्वा वयं जानीमः। अनेन अस्माकं लाभः कः इत्युक्ते
एवं वैदिकानि अन्यानि सूक्तान्यपि वयं स्वयमेव ज्ञातुं शक्नुमः, समर्थाः भवेम। तदर्थं एतत् प्रयोजनं एतद् आयोजनम् अत्र कृतमस्ति वेद 1 मध्ये। केवलं ऋग्वेदस्य संहिता, ब्राह्मणी, आरण्यकम्, उपनिषत्, एतेषु केचन भागाः तत्र पाठ्यार्थम् उपयुक्ताः वर्तन्ते। तदनन्तरं वेदात्री इत्यप्यस्ति। यदि भवन्तः इच्छन्ति इतोपि अग्रे गत्वा पठितुम् इच्छन्ति, वेदात्री इत्यप्यस्ति। तद् एलेक्टिव् अस्ति, पठनीयमेव इति नास्ति। किन्तु यावत्पर्यन्तं वयं वेदा 2 ऋग्वेदपर्यन्तम् आगच्छामः, अरे यजुर्वेदे किमस्ति इति कुतूहलं सामान्यतया अस्मासु जागर्ति। तर्हि वेद 3 मध्ये किमस्ति इत्युक्ते तत्र यजुर्वेदसम्बद्धाः मन्त्राः, यथा उदाहरणार्थं प्रसिद्धः मन्त्रः नमक चमक इति वदामः। तत्र तस्य अर्थः कः? रुद्राध्यायः, येन वयम् अभिषेकं, रुद्रस्य अभिषेकं कुर्मः। शिवरात्रिः आगच्छति, सर्वे वयं शृण्मः, ओं नमो भगवते रुद्राय इति आरभ्य। तर्हि तस्य वेदस्य अर्थः कः? यदि वेदस्य अर्थम् अज्ञात्वा वयम् अभिषेकं कुर्मः तर्हि महत्फलं प्राप्तुं न शक्नुमः। अतः तादृशाः मन्त्राः। एवं तत्र हिरण्यगर्भसूक्तम् इत्यस्ति। तादृशा मन्त्राणां, यजुर्वेदीयमन्त्राणाम् अर्थः कः इति एकः विषयः। यजुर्वेदेन सह तत्र वेद 3 मध्ये सामवेदः अपि अस्ति। वयं सर्वे जानीमः, सामवेदः इत्युक्ते तत्र गानमेव अधिकं भवति। तर्हि किमर्थं तादृशं गानं किमर्थमेव कुर्वन्ति? तत्र तस्य स्वरस्य अर्थः कः? अपि च सामवेदसम्बद्धाः केचन मन्त्राः, तेषाम् अर्थः अत्र पठनं क्रियते इति वेद 3 मध्ये। एवं वेद 4 अपि अस्ति। वेद 4 मध्ये तत्र अथर्ववेदस्य परिचयः। अथर्ववेदस्य विषये बहु लोके प्रथा अस्ति। यतः इदानीं ऋग्वेदे, यजुर्वेदे, सामवेदे च मोक्षस्य विषये अधिकः विषयः वर्तते। किन्तु अथर्ववेदे तावत् अस्माकं राष्ट्रस्य निर्माणं कथं, राष्ट्रस्य सेवायै अस्माभिः किं वा कर्तव्यम्, अथवा परिशुद्धा कृषिः नाम कीदृशी भवति, कृषिविषये तत्र उक्तमस्ति। नाम जीवनसम्बद्धाः विषयाः अथर्ववेदे उक्ताः सन्ति इति प्रसिद्धिः अस्ति। ऋग्वेदे, यजुर्वेदे, सामवेदे च लौकिकविषयस्य अपेक्षया पारलौकिकविषयः, मोक्षविषयः अधिकः वर्तते। अथर्ववेदे तावत् लौकिकविषयः अधिकः वर्तते। अतः तस्य अध्ययनं कुर्मश्चेत् लौकिकविषयस्यापि परिचयः भवति। अथवा परिसरः, एन्विरान्मेण्ट् इति वदामः, परिसरस्य विषये वेदे किम् उक्तमस्ति, एतत् सर्वमपि अस्माकं तत्र अथर्ववेदस्य अध्ययनेन ज्ञातं भवति। एवं रीत्या अस्माकं वेदः इति विभागः आरम्भे समग्रशास्त्राणां परिचयः इति दृष्ट्या वर्तते। अनन्तरं तावत् शास्त्रस्य अध्ययनार्थम् अस्माभिः किं ज्ञातव्यम्,